श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम्। सुदर्शनश्चक्रराजस्तेजो व्यूहो महाद्युतिः सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान् अनेकादित्यसङ्काशः प्रोद्यज्वालाभिरञ्जितः सौदामिनी सहस्राभो मणिकुण्डलशोभितः पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः हरान्तःकरणोद्भूतरोषभीषणविग्रहः हरिपाणिलसत्पद्मविहारारमनोहरः श्राकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः चतुर्दशसहस्रारश्चतुर्वेदमयो नलः भक्तचान्द्रमसज्ज्योतिर्भवरोगविनाशनः रेफात्मको मकारश्व रक्षोऽसृग्रूषिताङ्गकः सर्वदैत्यग्रीवनाळविभेदनमहागजः भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मा त्रिलोचनः नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः रक्तमाल्याम्बरधरो रक्तचन्दनरूषितः रजोगुणाकृतिः शूरो रक्षकुलयमोपमः नित्यक्षेमकरः प्राज्ञः पाषण्डजनखण्डनः नारायणाज्ञानुवर्ती नैगमान्तः प्रकाशकः बलिनन्दनदोर्दण्डखण्डनो विजयाकृतिः मित्रभावी सर्वमयो तमो विध्वंसकस्तथा रजःसत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृत् हरिमाया गुणोपेतः अव्ययोक्षस्वरूपभाक् परमात्मा परञ्ज्योतिः पञ्चकृत्यपरायणः ज्ञानशक्तिबलैश्वर्यवीर्यतेजः प्रभामयः सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः जीवो गुरुर्हंसरूपः पञ्चाशत्पीठरूपकः मातृका मण्डलाध्यक्षो मधुध्वंसी मनोमयः बुद्धिरूपश्चित्तसाक्षी सारोहंसाक्षरद्वयः मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः स्रष्टा क्रियास्पदः शुद्धः आधारश्चक्ररूपकः निरायुधो ह्यसंरम्भः सर्वायुधसमन्वितः ओङ्काररूपी पूर्णात्मा आङ्कारः साध्यबन्धनः ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः क्लीङ्कारमोहनाकारो हुम्भक्षोभणाकृतिः इन्द्रार्चितमनोवेगो धरणीभारनाशकः वीराराध्यो विश्वरूपो वैष्णवो विष्णुरूपकः सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः। श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम्। सुदर्शनश्चक्रराजस्तेजो व्यूहो महाद्युतिः सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान् अनेकादित्यसङ्काशः प्रोद्यज्वालाभिरञ्जितः सौदामिनी सहस्राभो मणिकुण्डलशोभितः पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः। हरान्तः करणोद्भूतरोषभीषणविग्रहः। हरिपाणिलसत्पद्मविहारारमनोहरः। श्राकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः। चतुर्दशसहस्रारश्चतुर्वेदमयो नलः। भक्तचान्द्रमसज्ज्योतिर्भवरोगविनाशनः। रेफात्मको मकारश्व रक्षोऽसृग्रूषिताङ्गकः। सर्वदैत्यग्रीवनाळविभेदनमहागजः। भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मा त्रिलोचनः। नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः। रक्तमाल्याम्बरधरो रक्तचन्दनरूषितः। रजोगुणाकृतिः शूरो रक्षकुलयमोपमः। नित्यक्षेमकरः प्राज्ञः पाषण्डजनखण्डनः। नारायणाज्ञानुवर्ती नैगमान्तः प्रकाशकः। बलिनन्दनदोर्दण्डखण्डनो विजयाकृतिः। मित्रभावी सर्वमयो तमो विध्वंसकस्तथा। रजःसत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृत्। हरिमाया गुणोपेतः अव्ययोक्षस्वरूपभाक्। परमात्मा परञ्ज्योतिः पञ्चकृत्यपरायणः। ज्ञानशक्तिबलैश्वर्यवीर्यतेजः प्रभामयः। सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः। जीवो गुरुर्हंसरूपः पञ्चाशत्पीठरूपकः। मातृका मण्डलाध्यक्षो मधुध्वंसी मनोमयः। बुद्धिरूपश्चित्तसाक्षी सारोहंसाक्षरद्वयः। मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः। स्रष्टा क्रियास्पदः शुद्धः आधारश्चक्ररूपकः। निरायुधो ह्यसंरम्भः सर्वायुधसमन्वितः। ओङ्काररूपी पूर्णात्मा आङ्कारः साध्यबन्धनः। ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः। क्लीङ्कारमोहनाकारो हुम्भक्षोभणाकृतिः। इन्द्रार्चितमनोवेगो धरणीभारनाशकः। वीराराध्यो विश्वरूपो वैष्णवो विष्णुरूपकः। सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः। नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः। श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम्। सुदर्शनश्चक्रराजस्तेजो व्यूहो महाद्युतिः। सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान्। अनेकादित्यसङ्काशः प्रोद्यज्वालाभिरञ्जितः। सौदामिनी सहस्राभो मणिकुण्डलशोभितः। पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः। हरान्तः करणोद्भूतरोषभीषणविग्रहः। हरिपाणिलसत्पद्मविहारारमनोहरः। श्राकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः। चतुर्दशसहस्रारश्चतुर्वेदमयो नलः। भक्तचान्द्रमसज्ज्योतिर्भवरोगविनाशनः। रेफात्मको मकारश्व रक्षोऽसृग्रूषिताङ्गकः। सर्वदैत्यग्रीवनाळविभेदनमहागजः। भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मा त्रिलोचनः। नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः। रक्तमाल्याम्बरधरो रक्तचन्दनरूषितः। रजोगुणाकृतिः शूरो रक्षकुलयमोपमः। नित्यक्षेमकरः प्राज्ञः पाषण्डजनखण्डनः। नारायणाज्ञानुवर्ती नैगमान्तः प्रकाशकः। बलिनन्दनदोर्दण्डखण्डनो विजयाकृतिः। मित्रभावी सर्वमयो तमो विध्वंसकस्तथा। रजःसत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृत्। हरिमाया गुणोपेतः अव्ययोक्षस्वरूपभाक्। परमात्मा परञ्ज्योतिः पञ्चकृत्यपरायणः। ज्ञानशक्तिबलैश्वर्यवीर्यतेजः प्रभामयः। सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः। जीवो गुरुर्हंसरूपः 50 पीठरूपकः। मातृका मण्डलाध्यक्षो मधुध्वंसी मनोमयः। बुद्धिरूपश्चित्तसाक्षी सारोहंसाक्षरद्वयः। मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः। स्रष्टा क्रियास्पदः शुद्धः आधारश्चक्ररूपकः। निरायुधो ह्यसंरम्भः सर्वायुधसमन्वितः। ओङ्काररूपी पूर्णात्मा आङ्कारः साध्यबन्धनः। ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः। क्लीङ्कारमोहनाकारो हुम्भक्षोभणाकृतिः। इन्द्रार्चितमनोवेगो धरणीभारनाशकः। वीराराध्यो विश्वरूपो वैष्णवो विष्णुरूपकः। सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः। नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः। श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम्। सुदर्शनश्चक्रराजस्तेजो व्यूहो महाद्युतिः। सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान्। अनेकादित्यसङ्काशः प्रोद्यज्वालाभिरञ्जितः। सौदामिनी सहस्राभो मणिकुण्डलशोभितः। पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः। हरान्तःकरणोद्भूतरोषभीषणविग्रहः। हरिपाणिलसत्पद्मविहारारमनोहरः। श्राकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः। चतुर्दशसहस्रारश्चतुर्वेदमयो नलः। भक्तचान्द्रमसज्ज्योतिर्भवरोगविनाशनः। रेफात्मको मकारश्व रक्षोऽसृग्रूषिताङ्गकः। सर्वदैत्यग्रीवनाळविभेदनमहागजः। भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मा त्रिलोचनः। नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः। रक्तमाल्याम्बरधरो रक्तचन्दनरूषितः। रजोगुणाकृतिः शूरो रक्षकुलयमोपमः। नित्यक्षेमकरः प्राज्ञः पाषण्डजनखण्डनः। नारायणाज्ञानुवर्ती नैगमान्तः प्रकाशकः। बलिनन्दनदोर्दण्डखण्डनो विजयाकृतिः। मित्रभावी सर्वमयो तमो विध्वंसकस्तथा। रजःसत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृत्। हरिमाया गुणोपेतः अव्ययोक्षस्वरूपभाक्। परमात्मा परञ्ज्योतिः पञ्चकृत्य परायणः। ज्ञानशक्तिबलैश्वर्यवीर्यतेजः प्रभामयः। सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः। जीवो गुरुर्हंसरूपः 50 पीठरूपकः। मातृका मण्डलाध्यक्षो मधुध्वंसी मनोमयः। बुद्धिरूपश्चित्तसाक्षी सारोहंसाक्षरद्वयः। मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः। स्रष्टा क्रियास्पदः शुद्धः आधारश्चक्ररूपकः। निरायुधो ह्यसंरम्भः सर्वायुधसमन्वितः। ओङ्काररूपी पूर्णात्मा आङ्कारः साध्यबन्धनः। ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः। क्लीङ्कारमोहनाकारो हुम्भक्षोभणाकृतिः। इन्द्रार्चितमनोवेगो धरणीभारनाशकः। वीराराध्यो विश्वरूपो वैष्णवो विष्णुरूपकः। सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः। नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः। श्रीसुदर्शनाष्टोत्तरशतनामस्तोत्रम्। सुदर्शनश्चक्रराजस्तेजो व्यूहो महाद्युतिः। सहस्रबाहुर्दीप्ताङ्गः अरुणाक्षः प्रतापवान्। अनेकादित्यसङ्काशः प्रोद्यज्वालाभिरञ्जितः। सौदामिनी सहस्राभो मणिकुण्डलशोभितः। पञ्चभूतमनोरूपो षट्कोणान्तरसंस्थितः। हरान्तःकरणोद्भूतरोषभीषणविग्रहः। हरिपाणिलसत्पद्मविहारारमनोहरः। श्राकाररूपः सर्वज्ञः सर्वलोकार्चितप्रभुः। चतुर्दशसहस्रारश्चतुर्वेदमयो नलः। भक्तचान्द्रमसज्ज्योतिर्भवरोगविनाशनः। रेफात्मको मकारश्व रक्षोऽसृग्रूषिताङ्गकः। सर्वदैत्यग्रीवनाळविभेदनमहागजः। भीमदंष्ट्रोज्ज्वलाकारो भीमकर्मा त्रिलोचनः। नीलवर्त्मा नित्यसुखो निर्मलश्रीर्निरञ्जनः। रक्तमाल्याम्बरधरो रक्तचन्दनरूषितः। रजोगुणाकृतिः शूरो रक्षकुलयमोपमः। नित्यक्षेमकरः प्राज्ञः पाषण्डजनखण्डनः। नारायणाज्ञानुवर्ती नैगमान्तः प्रकाशकः। बलिनन्दनदोर्दण्डखण्डनो विजयाकृतिः। मित्रभावी सर्वमयो तमो विध्वंसकस्तथा। रजःसत्त्वतमोद्वर्ती त्रिगुणात्मा त्रिलोकधृत्। हरिमाया गुणोपेतः अव्ययोक्षस्वरूपभाक्। परमात्मा परञ्ज्योतिः पञ्चकृत्य परायणः। ज्ञानशक्तिबलैश्वर्यवीर्यतेजः प्रभामयः। सदसत्परमः पूर्णो वाङ्मयो वरदोच्युतः। जीवो गुरुर्हंसरूपः 50 पीठरूपकः। मातृका मण्डलाध्यक्षो मधुध्वंसी मनोमयः। बुद्धिरूपश्चित्तसाक्षी सारोहंसाक्षरद्वयः। मन्त्रयन्त्रप्रभावज्ञो मन्त्रयन्त्रमयो विभुः। स्रष्टा क्रियास्पदः शुद्धः आधारश्चक्ररूपकः। निरायुधो ह्यसंरम्भः सर्वायुधसमन्वितः। ओङ्काररूपी पूर्णात्मा आङ्कारः साध्यबन्धनः। ऐङ्कारो वाक्प्रदो वाग्मी श्रीङ्कारैश्वर्यवर्धनः। क्लीङ्कारमोहनाकारो हुम्भक्षोभणाकृतिः। इन्द्रार्चितमनोवेगो धरणीभारनाशकः। वीराराध्यो विश्वरूपो वैष्णवो विष्णुरूपकः। सत्यव्रतः सत्यपरः सत्यधर्मानुषङ्गकः। नारायणकृपाव्यूह तेजश्चक्रः सुदर्शनः।